एकादश स्कन्धः अथ चतुर्विंशोऽध्यायः 24th chapter श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि साङ्ख्यं पूर्वैर्विनिश्चितम् यद्विज्ञाय पुमान् सद्यो जह्याद्वैकल्पिकं भ्रमम् श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि साङ्ख्यं पूर्वैर्विनिश्चितम् यद्विज्ञाय पुमान् सद्यो जह्याद्वैकल्पिकं भ्रमम् आसे ज्ञानमतो ह्यर्थ एकमेवाविकल्पितम् यदा विवेकनिपुणा आदौ कृतयुगे युगे तन्माया फलरूपेण केवलं निर्विकल्पितम् वाङ्मनो गोचरं सत्यं द्विधा समभवद्बृहत् वाङ्मनो गोचरं सत्यं द्विधा समभवद्बृहत् वाङ्मनो गोचरं सत्यं द्विधा समभवद्बृहत् तन्माया फलरूपेण केवलं निर्विकल्पितम् वाङ्मनो गोचरं सत्यं द्विधा समभवद्बृहत् तयोरेकतरो ह्यर्थः प्रकृतिस्थो भयात्मिका ज्ञानं तु अन्यतमो भावः पुरुषस्योभिधीयते तमो रजः सत्त्वमिति प्रकृतेरभवं गुणाः मया प्रक्षोभ्यमानायाः पुरुषानुमतेन च तेभ्यः समभवत् सूत्रं महान् सूत्रेण संयुतः
ततो विकुल्बतो जातः अहङ्कारो यो विमोहनः अहङ्कारो यो विमोहनः ततो विकुर्वतो जातः अहङ्कारो यो विमोहनः तेन समभवत्सूत्रं महान् सूत्रेण संयुतः ततो विकुर्वतो जातः अहङ्कारो यो विमोहनः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिवृत् वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिवृत् वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिवृत् तन्मातेन्द्रियमनसां कारणं चिदचिन्मयः तन्मात्रेन्द्रियमनसा कारणं चिदचिन्मयः तन्मात्रेन्द्रियमनसा कारणं चिदचिन्मयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिवृत् तन्मात्रेन्द्रियमनसा कारणं चिदचिन्मयः अर्थः तन्मात्रिकान् जज्ञे तामसादिन्द्रियाणि च तन्मात्रिकान् जज्ञे तामसादिन्द्रियाणि च अर्थः तन्मात्रिकान् जज्ञे तामसादिन्द्रियाणि च तैजसात् देवता सन्नेकादश च वैकृतात् देवताः सन्नेकादश च वैकृताः तेजसा देवताः सन्नेकादश च वैकृताः अर्थः तन्मात्रिकान् जज्ञे तामसादिन्द्रियाणि च तेजसा देवताः सन्नेकादश च वैकृताः मया संज्योतिता भावाः सर्वे संहत्यकारिणः मया संज्योतिता भावाः सर्वे संहत्यकारिणः मया संज्योतिता भावाः सर्वे संहत्यकारिणः अण्डमुत्पादयामासुः ममायतनमुत्तमम् अण्डमुत्पादयामासो ममायतनमुत्तमम् अण्डमुत्पादयामासो ममायतनमुत्तमम् मया संचोलिता भावाः सर्वे संहत्यकारिणः अण्डमुत्पादयामासो ममायतनमुत्तमम् तस्मिन्नहं समभवम् अण्डे सलिलसंस्थितौ तस्मिन्नहं समभवम् अण्डे सलिलसंस्थितौ तस्मिन्नहं समभवम् अण्डे सलिलसंस्थितौ मम नाभ्याम् अभूत्पद्मं विशाख्यं तत्र चात्मभूः मम नाभ्याम् अभूत्पद्मं विशाख्यं तत्र चात्मभूः मम नाभ्याम् अभूत्पद्मं विशाख्यं तत्र चात्मभूः तस्मिन्नहं समभवाण्डे सलिलसंस्थितौ मम नाभ्याम् अभूत्पद्मं विशाख्यं तत्र चात्मभूः सोऽसृजत्तपसा युक्तः रजसा मदनुग्रहात् तपसा युक्तः रजसा मदनुग्रहात् तपसा युक्तः रजसा मदनुग्रहात् लोकान् सपालान् विश्वात्मा भूर्भुवस्वरिति त्रिधा लोकान् सपालान् विश्वात्मा भूर्भुवस्वरिति त्रिधा लोकान् सपालान् विश्वात्मा भूर्भुवस्वरिति त्रिधा सोऽसृजत्तपसा युक्तः रजसा मदनुग्रहात् लोकान् सपालान् विश्वात्मा भूर्भुवस्वरिति त्रिधा
देवानामोक आसीत् स्वर्भूतानां च भुवः पदम् देवानामोकासीत् सर्वभूतानां च भुवः देवानामोकासीत् सर्वभूतानां च भुवः मर्त्यादीनां च भूर्लोकः सिद्धानां तृतीयात् परम् मर्त्यादीनां च भूर्लोकः सिद्धानां तृतीयात् परम् मर्त्यादीनां च भूर्लोकः सिद्धानां तृतीयात् परम् देवानां भूतमासीत् सर्वभूतानां च भुवः पदम् मर्त्यादीनां च भूर्लोकः सिद्धानां तृतीयात् परम् अधोऽसुराणां नागानां भूमेरोकोऽसृजत् प्रभुः असुराणां नागानां भूमेरोऽसृजत् प्रभुः असुराणां नागानां भूमेरोऽसृजत् प्रभुः त्रिलोक्यां गतयः सर्वाः कर्मणां त्रिगुणात्मना त्रिलोक्यां गतयः सर्वाः कर्मणां त्रिगुणात्मना त्रिलोक्यां गतयः सर्वाः कर्मणां त्रिगुणात्मना अधोऽसुराणां नागानां भूमेरोऽसृजत् प्रभुः त्रिलोक्यां गतयः सर्वाः कर्मणां त्रिगुणात्मना योगस्य तपसश्चैव न्यासस्य गतयो मलाः योगस्य तपसश्चैव न्यासस्य गतयो मलाः योगस्य तपसश्चैव न्यासस्य गतयो मलाः महर्जनस्तपः सत्यं भक्तियोगस्य मद्गतिः महर्जनस्तपः सत्यं भक्तियोगस्य मद्गतिः महर्जनस्तपः सत्यं भक्तियोगस्य मद्गतिः योगस्य तपसश्चैव न्यासस्य गतयो मलाः महर्जनस्तपः सत्यं भक्तियोगस्य मद्गतिः मया कालात्मना धात्रा कर्मयुक्तमिदं जगत् कालात्मना कर्मयुक्तमिदं जगत् मया कालात्मना कर्मयुक्तमिदं जगत् गुणप्रवाहये तस्मिन् मज्जन्ति निमज्जति गुणप्रवाहये तस्मिन् मज्जन्ति निमज्जति गुणप्रवाहये तस्मिन् मज्जति निमज्जति मया कालात्मना कर्मयुक्तमिदं जगत् गुणप्रवाहये तस्मिन् मज्जति निमज्जति अनुर्बृहत्कृशस्थूलो यो यो भावः प्रसिद्ध्यति अनुबृहत्कृशस्थूलो यो यो भावः प्रसिद्ध्यते अनुबृहत्कृशस्थूलो यो यो भावः प्रसिद्ध्यते सर्वोऽपि उभयसंयुक्तः प्रकृत्या पुरुषेण च सर्वोऽपि उभयसंयुक्तः प्रकृत्या पुरुषेण च सर्वोऽपि उभयसंयुक्तः प्रकृत्या पुरुषेण च अनुबृहत्कृशस्थूलो यो यो भावः प्रसिद्ध्यते सर्वोऽपि उभयसंयुक्तः प्रकृत्या पुरुषेण च यस्तु यस्यादिरन्तश्च स वै मध्यं च तस्य सन् यस्यादिरन्तश्च वै मध्यं च तस्य सन् यस्यादिरन्तश्च स वै मध्यं च तस्य सन् विकारो व्यवहारार्थो यथा तैजसपाप्तिवा विकारो व्यवहारार्थो यथा तैजसपाप्तिवा विकारो व्यवहारार्थो यथा तैजसपाप्तिवा यस्तु यस्यादिरन्तश्च स वै मध्यं च तस्य सन् विकारो व्यवहारार्थो
यदुपादाय पूर्वस्तु भावो विकुरुते परम् यदुपादाय पूर्वस्तु भावो विकुरुते परम् यदुपादाय पूर्वस्तु भावो विकुरुते परम् आदिरन्तो यदा यस्य तत्सत्यमभिधीयते आदिरन्तो यदा यस्य तत्सत्यमभिधीयते आदिरन्तो यदा यस्य तत्सत्यमभिधीयते यदुपादाय पूर्वस्तु भावो विकुरुते परम् आदिरन्तो यदा यस्य तत्सत्यमभिधीयते प्रकृतिर्प्रकृतिः यस्योपादानमाधारः पुरुषः परः ततो विव्यञ्जकः कालः ब्रह्म तत्त्रितनयं त्वहम् प्रकृतिः यस्योपादानमाधारः पुरुषः परः सतोऽभिव्यञ्जकः कालः ब्रह्म तत्त्रितयं त्वहम् सर्गः प्रवर्तते तावत् पौर्वापर्येण नित्यशः सर्गः प्रवर्तते तावत् पौर्वापर्येण नित्यशः महान् गुणविसर्गार्थः स्थित्यन्तो यावदीक्षणम् महान् गुणविसर्गार्थः स्थित्यन्तो यावदीक्षणम् महान् गुणविसर्गार्थः स्थित्यन्तो यावदीक्षणम् सर्गः प्रवर्तते तावत् पौर्वापर्येण नित्यशः महान् गुणविसर्गार्थः स्थित्यन्तो यावदीक्षणम् विरान्मया साध्यमानो लोककल्पविकल्पकः विरान्मया साध्यमानो लोककल्पविकल्पकः विरान्मया साध्यमानो लोककल्पविकल्पकः पञ्चत्वाय विशेषाय कल्पते भुवनैः सह पञ्चत्वाय विशेषाय कल्पते भुवनैः सह पञ्चत्वाय विशेषाय कल्पते भुवनैः सह विरान्मया साध्यमानो लोककल्पविकल्पकः पञ्चत्वाय विशेषाय कल्पते भुवनैः सह अन्ने प्रलीयते मत्यम् अन्नं धानासु लीयते अन्ने प्रलीयते मध्यम् अन्नं धानासु लीयते अन्ने प्रलीयते मध्यम् अन्नं धानासु लीयते दाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते दाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते दाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अन्ने प्रलीयते मध्यम् अन्नं धानासु लीयते दाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अप्सुः प्रलीयते गन्ध आपश्च स्वगुणे रसे प्रलीयते गन्ध आपश्च स्वगुणे रसे अपसु प्रलीयते गन्ध आपश्च स्वगुणे रसे लीयते ज्योतिषिरसो ज्योतिरूपे प्रलीयते लीयते ज्योतिषरसो ज्योतिरूपे प्रलीयते लीयते ज्योतिषरसो ज्योतिरूपे प्रलीयते अप्सु प्रलीयते गन्धवापश्च स्वगुणे रसे लीयते ज्योतिषरसो ज्योतिरूपे प्रलीयते रूपं वायौ स च स्पर्शे लीयते सोऽपि चाम्बरे रूपमेवायो स च स्पर्शे लीयते सोऽपि चाम्बरे
अम्बरं शब्दतन्मात्र इन्द्रियाणि स्वयोनिषु अपरं सप्तमात्र इन्द्रियाणि स्वयोनिषु अम्बरं सप्तमात्र इन्द्रियाणि स्वयोनिषु रूपं वायो सचस्पर्शे दीयते सोऽपि चाम्बरे अम्बरं सप्तमात्र इन्द्रियाणि स्वयोनिषु योनिर्वैकारिके सौम्य लीयते मनसीश्वरे योनिर्वैकारिके सौम्य लीयते मनसीश्वरे योनिर्वैकारिके सौम्य लीयते मनसीश्वरे शब्दो भूतादिमप्येति भूतादिर्महतिः प्रभुः शब्दो भूतादिमप्येति भूतादिर्महतिः प्रभुः शब्दो भूतादिमप्येति भूतादिर्महतिः प्रभुः योनिर्वैकारिके सौम्य लीयते मनसीश्वरे शब्दो भूतादिमप्येति भूतादिर्महतिः प्रभुः सलीयते महान् स्वेषु गुणेषु गुणवत्तमः सलीयते महान् स्वेषु गुणेषु गुणवत्तमः सलीयते महान् स्वेषु गुणेषु गुणवत्तमः ते व्यक्ते सम्प्रलीयन्ते तत्काले लीयते व्यये ते व्यक्ते सम्प्रलीयन्ते तत्काले लीयते व्यये ते व्यक्ते सम्प्रलीयन्ते तत्काले लीयते व्यये सलीयते महान् स्वेषु गुणेषु गुणवत्तमः ते व्यक्ते सम्प्रलीयन्ते तत्काले लीयते व्यये कालो मायामये जीवे जीव आत्मनि मय्यजे कालो मायामये जीवे जीव आत्मनि मय्यते कालो मायामये जीवे जीव आत्मनि मय्यते आत्मा केवल आत्मस्थो विकल्पापाय लक्षणः आत्मा केवल आत्मस्थो विकल्पापाय लक्षणः आत्मा केवल आत्मस्थो विकल्पापाय लक्षणः कालो मायामये जीवे जीव आत्मनि मय्यते आत्मा केवल आत्मस्थो विकल्पापाय लक्षणः एवम् अन्वीक्षमाणस्य कथं वैकल्पिको भ्रमः एवं अन्वीक्षमाणस्य कथं वैकल्पिको भ्रमः एवं अन्वीक्षमाणस्य कथं वैकल्पिको भ्रमः मनसो हृदि तिष्ठेत व्योम्निवार्कोदये नमः मनसो हृदि तिष्ठेत योनिवार्कोदये नमः मनसो हृदि तिष्ठेत योनिवार्कोदये नमः एवम् अन्वीक्षमाणस्य कथं वैकल्पिको भ्रमः मनसो हृदि तिष्ठेत योनिवार्कोदये नमः एष साङ्ख्यविधिः प्रोक्तः संशयग्रन्थिभेदनः एवं प्रोक्तः संशयग्रन्थिभेदनः एषाङ्ख्यविधिः प्रोक्तः संशयग्रन्थिभेदनः प्रतिलोमानुलोमाभ्यापरापरदिशामया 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 एष साङ्ख्यविधिः प्रोक्तः संशयग्रन्थिभेदनः प्रतिलोमानुलोमाभ्यापरापरदिशामया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 24 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 24
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे